अनुभूतिः अनन्याधीनस्वधर्मव्यवहार स्वसम्बन्धाद् अर्थान्तरे तद्धर्मव्यवहारहेतुत्वात् इति अनुमानप्रयोगः कृतः अद्वैतिभिः अनुभूतेः स्वप्रकाशत्वसाधनाय। अयम् अनुमानप्रयोगः अस्माकमपि इष्टः इति मया उक्तम्। पूर्वं यत् दलप्रयोजनम् उक्तं तत् तथैव तिष्ठतु। इदानीं तत्त्वटीकाम् अनुसृत्य दलप्रयोजनम् उच्यते। तत्त्वटीकायां दलप्रयोजनं संक्षिप्तं वर्तते, अतः तत्त्वटीकाम् अनुसृत्य उच्यते। ग्रन्थलाघवार्थं प्रयोगद्वयमपि तन्त्रेण कृतमस्ति। अनुभूतिः अनन्याधीनस्वधर्मा, अनुभूतिः अनन्याधीनस्वव्यवहार इति प्रयोगद्वयं कर्तव्यं। ग्रन्थलाघवं मत्वा प्रयोगद्वयं तन्त्रेण कृतम्। पिशाचानां पिशाचभाषया उत्तरं देयम् इति न्यायेन परमतम् अन्वारुह्य प्राकट्यम् अभ्युपगम्य प्रथमानुमानप्रयोगः कृतः। अन्यथा अपसिद्धान्तदोषः भवति। सुसिद्धान्ते प्राकट्यस्य अङ्गीकारे प्राकट्यघटित एतादृश पदार्थान् निर्वचनं कर्तुं न शक्यते इति। अत्र हेतुद्वयं लब्धं। स्वसम्बन्धात् अर्थान्तरे तद्धर्म हेतुत्वम् इति एको हेतुः। स्वसम्बन्धात् अर्थान्तरे तद्व्यवहार हेतुत्वम् इति अपरो हेतुः। इदं हेतुद्वयं किं सम्भावनातर्कः उत वस्तुतः अनुमानतर्कः? अनुमानं चेत् शोधनं कर्तव्यं। सम्भावनातर्कः नाम परमतस्य खण्डनार्थं क्रियमाणः तर्कः। तत्र अत्यन्तशोधनम् अपेक्षते। शास्त्रे सम्भावनातर्कः इति उच्यते। परन्तु इदम् अनुमानद्वयमेव इति ये इच्छन्ति तेषां पक्षे दलप्रयोजनं कर्तव्यम्। सम्भावनातर्कः इति पक्षे दलप्रयोजनस्य कथनं नातीव आवश्यकम्। तत्रापि कथञ्चित् वक्तुं शक्यते, परन्तु तत्र नोच्यते। प्रतिबन्ध्यादिकं क्रियते तर्करीत्या उच्यते। यदि तथा भवेत् तथा एवं भवेत्। तथा ब्रह्मसूत्रेषु केषुचित् स्थलेषु सूत्रस्य तर्करूपत्वमपि वर्तते। प्रायः बहुषु सूत्रेषु अनुमानरूपत्वं लभ्यते। पक्षसाध्य हेतुनिर्देशः तत्र प्रतिपादयितुं शक्यते, परन्तु केषुचित् स्थलेषु तथा न भवति, न प्रयोजनवत्वात् इति सूत्रमस्ति। तत्र अनुमानप्रयोगः न तर्कः। इदम् अनुमानद्वयमेव इति ये इच्छन्ति तेषां पक्षे एवं प्रयोगः। अनुभूतिः परगत स्वजन्य धर्म अत्यंत सजातीय स्व अवश्यं भावी धर्म वत्वे स्व अत्यंत सजातीय अपेक्षा नेव रहिता स्वविजातीय स्व अनंतर कालोत्तर काल अनुवृत्ति रहित धर्म हेतुत्वात्
इति अत्र अनुमानप्रयोगः निष्कृष्य आचार्यैः प्रदर्शितः। अत्रत्य अनुमानप्रयोगः श्रुतप्रकाशिकायां वर्तमानः एव। श्रुतप्रकाशिकायां क्रमेण उपवादनं कृतमस्ति, अत्र तु निष्कर्षः प्रदर्शितः। तदनन्तरं दृढप्रयोजनम् उच्यते। अनुभूतिः परगत स्वजन्य धर्म अत्यंत सजातीय स्वावश्यं भावी धर्म भाक्त्वे इति तत्र प्रयोगः अस्ति। अत्र स्वावश्यं भावी धर्म योगे स्व अत्यंत सजातीय अपेक्षा नियमरहिता एतावत्पर्यन्तं पक्षसाध्यनिर्देशः। स्वजातीये स्वानन्तरकालोत्तरकाल अनुवृत्तिरहित धर्महेतुत्वात् अत्र परगतत्वं कुतः उक्तम्? पश्यन्तु, परगत स्वजन्य धर्म अत्यंत सजातीय स्वावश्यं भावी धर्म भक्त्वे स्व अत्यंत सजातीय अपेक्षा नियमरहिता इत्युच्यते। परगत इति कुतः उक्तम्? जन्य इति कुतः उक्तम्? अत्यंत सजातीय इत्यत्र अत्यन्तपदं कुतः उक्तम्? सजातीय इति कुतः उक्तम्? अवश्यं भावित्वम् इति कुतः उक्तम्? स्वात्यंत सजातीय अपेक्षा नियमरहिता इत्युक्ते तत्र नियमशब्दः कुतः? एतत् सर्वं क्रमेण भवति। यदि परगत इति नोच्यते तर्हि बाधा भवति। स्वजन्य धर्म अत्यंत सजातीय स्वावश्यं भावी धर्म शब्देन स्वगत धर्मोऽपि स्वीकर्तुं शक्यते। तत्र परगत इति नोच्यते चेत् बाधो भवति। कथं बाधा इत्येत् स्वजन्य धर्म अत्यंत सजातीय स्वावश्यं भावी धर्मः इत्युक्तौ स्वगत धर्मः न भवति किल। स्वगत धर्मः स्वजन्यः न भवति। स्वगत धर्मः स्वजन्यः न भवति इति दोषः भवति, बाधो भवति। स्वजन्य इति नोच्यते चेत् बाधो भवति वा? बाधा न भवति, असिद्धिर्भवति। परगत इति न भवति चेत् स्वजन्यधर्मशब्देन स्वगतधर्मः स्वीकर्तुं न शक्यते। स्वजन्यधर्मपदेन स्वगतधर्मः स्वीकर्तुं न शक्यते। न हि स्वगतधर्मः स्वजन्यः न भवति। स्वगतधर्मः स्वजन्यः न भवति। अतः तत्र किं भवति? स्वजन्यधर्मपदेन परगतधर्म एव ग्राह्यः इति प्रदर्शनार्थं परगत इति। परगते तनुपादाने अविशेषेण सुनिष्ठधर्मः परगतधर्मश्च स्वीक्रियेते। तदानीं स्वगतधर्मस्य स्वजन्यत्वं न भवति इति कृत्वा बाधः न भवति। अप्रसिद्धिरपि न भवति। तत्र किं भवति? यतः स्वजन्यधर्मः इत्युक्ते यदि स्वगतधर्मः न भवति तर्हि परगतधर्मः स्वीक्रियेताम्। कथं स्वगतधर्मः स्वस्य तथा नोच्यते? तथा नास्ति। उपादानत्वेन स्वगतधर्मः स्वजन्य स्वम् उपादानकारणं स्वगतधर्मस्य स्वजन्यं स्वगतधर्मः। उपादान उपादेयो ऐक्यं स्वमते स्वीक्रियते, तेषां मते स्वीक्रियते वा? तथा नास्ति। उपादान उपादेयो ऐक्यं
तेषां मते न स्वीक्रियते किल। अतः सर्वसाधारण्ये इदम् अनुमानं वक्तव्यम्। अतः अत्र ग्रन्थकारे उक्तं स्थानप्रदर्शनं कृतं तावदेव। अत्र बाधा असिद्धिर्वा वक्तुं न शक्यते इदानीम्। एवञ्च स्वस्मिन् स्वजन्यधर्मः असिद्धः इति कृत्वा परगत इत्युक्तं। परगत इत्यनेन स्वजन्य परगतधर्मः एव स्वीकर्तव्यः समन्वयार्थम्। जन्य इति यदि न भवति, परगत स्वजन्यधर्म अत्यन्तसजातीय इत्युक्तौ परगतः यः स्वजन्यधर्मः तद् अत्यन्तसजातीय इति अस्ति किल। तत्र स्वजन्य इति मास्तु। स्वजन्य इति यदि न भवति तर्हि किं भवति अवशिष्टं? परगत स्वावश्यं भावी धर्मयोगे स्वात्यन्तसजातीय अपेक्षा नियमरहिता इति लभ्यते। स्वजन्य इति तु धर्मविशेषणं। स्वजन्यत्वम् यदि नोच्यते तर्हि प्रतियोगी न भवति चेत् तदत्यन्तसजातीय इत्यपि न भविष्यति, तदपि अनावश्यकं। तर्हि परगत धर्मयोगे, परगत स्वावश्यं भावी धर्मयोगे इत्यपि न भवति। धर्मस्य विषयेण परगत इत्यपि न भविष्यति, तर्हि धर्मयोगे इति भविष्यति। स्वधर्म अत्यन्तसजातीय इत्यपि न भवति। यतः स्वजन्यधर्म अत्यन्तसजातीय इत्यत्र सजातीयत्वस्य यत् प्रतियोगी, सजातीयत्वस्य प्रतियोगी स्वजन्यधर्मः। यदि स्वजन्ये इति नोच्यते तर्हि प्रतियोगिनिर्देशः नास्ति चेत् स्वजन्यधर्मात्यन्त स्वावश्यं भावी धर्म इत्यपि न भविष्यति। तर्हि धर्मवत्वे इति भविष्यति। धर्मशब्देन एकत्वं स्वीक्रियते। अनुभूतेः एकत्ववत्वे स्वात्यन्तसजातीय अपेक्षा नियमराहित्यं वर्तते एव। एकत्वं तावत् अनुभूतेर्धर्मः, सर्वस्य वस्तुनः एकत्वमस्ति, अतः सिद्धसाधनं भविष्यति। अतः स्वजन्य तर्हि किम् आयाति? स्वजन्यधर्म सजातीय स्वावश्यं भावी धर्मयोगे। तादृशः धर्मः एकत्वादिः न भवति। एकत्वं तु न स्वजन्य, तत्र एकत्वादिः परत्र न स्वजन्यधर्मः, न स्वजन्यधर्मः किल। अतः स्वजन्यधर्मसजातीयधर्मवत्वे इत्युक्तौ एकत्वादिकं स्वीकर्तुं न शक्यते, अनुभूतिनिष्ठम्। पुनः दोषः भवति स्वजन्यधर्म सजातीय स्वावश्यं भावी धर्मवत्वे इत्येवस्तु अत्यन्तसजातीय इति मास्तु चेत् पुनः एकत्वमादाय सिद्धसाधनं भवति। स्वजन्यधर्मः परगतः यः कोऽपि रूपित्वादिधर्मः। दृष्टान्ते पक्षे अनुभूतौ स्वजन्यधर्मः परगतः ज्ञातताख्यधर्मः। तादृशधर्म सजातीय स्वावश्यं भावी धर्मः एकत्वरूपधर्मः। एकत्वं केनापि रूपेण सजातीयं वर्तते इति कृत्वा पुनः सिद्धसाधनं भविष्यति। अतः अत्यन्तसजातीयम् इत्युक्तं। तत्र यो धर्मः जायते प्रकाशाख्यो धर्मः तत्सजातीयः धर्मः एव ग्राह्यः। अत्यन्तसजातीयः धर्मः प्रकाशः एव भवितुमर्हति, न एकत्वादिः। अत्र कश्चित् प्रश्नः कर्तुं शक्यते। स्वावश्यं भावी इति कश्चित् अंशः वर्तते। स्वावश्यं भावी इति दलस्य तत्त्वे एकत्वादिकमादाय सिद्धसाधनं भवति वा?
स्वावश्यं भावी धर्म इत्यनेन एकत्वादिकं स्वीकर्तुं शक्यते वा? तत्र स्वजन्यधर्मः तत्र ज्ञातताख्यधर्मः प्रकाशाख्यः धर्मः तत्सजातीयः यः स्वावश्यं भावी धर्मः एकत्वम् इति वक्तुं शक्यते वा इति चेत् एकत्वं वक्तुं शक्यते। सर्वस्य वस्तुनः एकत्वादिः अवश्यं भावी धर्मः इति कृत्वा स्वावश्यं भावी धर्मपदेन एकत्वादिकं स्वीकृत्य सिद्धसाधनं भवितुमर्हति। अतः अत्यन्तसजातीय इति। अत्र सजातीय इति कुतः उक्तम्? स्वगत परगत स्वजन्यधर्म अत्यन्तसजातीय इत्युक्तं किल? तथा मास्तु। परगत स्वजन्य धर्म वत्वे स्वात्यन्तसजातीय अपेक्षा नियमरहिता अनुभूतिः इत्येव उच्यताम्। अत्यन्तसजातीय स्वावश्यं भावी धर्म इत्यत्र अत्यन्तसजातीय इति कुतः उक्तम् इति चेत् परगतः यः स्वजन्यः धर्मः प्राकट्यं तत्प्राकट्यम् अनुभूतौ तु नास्ति किल? तत् सजातीयं प्राकट्यमेव अनुभूतौ अस्माभिः इतरनिरपेक्षम् इत्युच्यते। ज्ञायते वा? अतः तत्र सजातीय इत्युक्तम्। अन्यमात्रनिष्ठस्य धर्मस्य सुनिष्ठत्वं वक्तुं न शक्यते। स्वावश्यं भावी इति नोच्यते चेत् परगत इत्यत्र परपदेन बोद्ध ज्ञाता स्वीक्रियते। ज्ञातृगत स्वजन्य धर्मः सुखादिधर्मः स्वं बुद्धि परगतः ज्ञातृगतः स्वजन्यधर्मः सुखादिधर्मः तत् अत्यन्तसजातीयः धर्मः ज्ञाने नास्ति किल? ज्ञाने नास्ति चेत् बाधो भवति। परगत इत्यत्र परपदेन ज्ञाता स्वीक्रियते। तद्गत स्वजन्यधर्मः सुखादिः तत्सजातीय स्वावश्यं भावी तत्सजातीयः धर्मः तत्सजातीयः धर्मः बुद्धौ नास्ति इति कृत्वा बाधदोषः भवति। अयम् अंशः श्रुतप्रकाशिकायाम् उक्तः। श्रुतप्रकाशिकायाम् उक्तः अन्यः अंशः वर्तते दृष्टान्तस्य साध्यशून्यत्वम् इति। रूपादिश्चाक्षुषादौ इत्युक्तं किल? रूपं तावत् स्वाश्रयस्य रूपित्वम् आपादयति। रूपे तावत् रूपित्वं नापादयति। परगत स्वजन्य धर्म अत्यन्तसजातीय धर्मभाक्त्वं तत्र वक्तुं न शक्यते। रूपित्वरूपधर्मभाक्त्वं तत्र वक्तुं न शक्यते इति तत्र दृष्टान्ते साध्यशून्यम्। पक्षे साध्याभावः भवति बुद्धिमेव आदाय। तदर्थं स्वावश्यं भावित्वम् इत्युक्तम्। स्वावश्यं भावित्वम् इत्युक्तौ तत्र रूपित्वं स्वावश्यं भावी धर्मः नास्ति। रूपं प्रत्यक्षत्वाय रूपित्वं नापेक्षते।
प्रकृते पश्यतु बुद्धिस्तावत् सुखादिकं जनयति, परन्तु सुखादि सजातीयः धर्मः बुद्धौ नास्ति। इति किल भवता उक्तं, तत्र एवम् उच्यते, बुद्धिव्यतिरिक्ते ज्ञातरि बुद्धिजन्य सुखादि सजातीयाः धर्माः न भवन्ति इत्युक्तं किल। अत्र अस्माभिः किम् उच्यते, परगत स्वजन्य धर्म अत्यंत सजातीय स्वावश्यं भावी धर्मः एव विवक्ष्यते। अत्र स्वजन्य धर्मपदेन सुखादिः स्वीक्रियते। तत्सजातीयः धर्मः बुद्धौ नास्ति किल भवता उच्यते। तत्सजातीयः स्वावश्यं भावी धर्मः एव अस्माकम् अपेक्षितः। तत्सजातीयः स्वावश्यं भावी धर्मः इत्युक्तौ बाधः न भवति इति। कथं वारणं कर्तुं शक्यते? बाधः दृष्टान्ते साध्यवैकल्यं च उक्तम्। बाधः दृष्टान्ते साध्यवैकल्यं च उक्तौ। स्वावश्यं भावी धर्मवत्वम् इति कथनेन सुखादिसजातीयाः अत्यन्तसजातीयाः धर्माः सुखादयः एव। ते न भवन्ति चेदपि स्वावश्यं भावी धर्माः भवन्ति। स्वावश्यं भावी धर्माः इत्यनेन स्वबुद्धि तदवश्यं भावी धर्मः न सुखादि। यतः सुखादीनां धर्मत्वमेव नास्ति, सुखादीनां बुद्धिधर्मत्वमेव नास्ति। अतः स्वावश्यं भावी धर्मपदेन सुखादिसजातीय धर्माः स्वीकर्तुं न शक्यते। सुखादिसजातीयाः ये स्वावश्यं भावी धर्माः तद्भावत्वे एव इतरनिरपेक्ष्यम् अस्माभिः स्थास्यते। अतः एतादृश सुखादिधर्माः स्वीकृत्य न शक्यन्ते चेत् कथं दोषः भवति? भवता दोषः कथम् उक्तः? सुखादि सजातीयाः धर्माः सुखादयः तद्वत्वमेव नास्ति किल इति दोषः उक्तः। इदानीं सुखादयः एव स्वीकर्तुं न शक्यन्ते। तत्र विशेषणान्तरमपि वर्तते, स्वावश्यं भावित्वम्, स्वावश्यं भाविधर्मत्वम्। बोधगत यत्किञ्चित् धर्म अत्यन्तसजातीयधर्मवत्वं वक्तव्यं किल, अन्यथा बाधः भवति। नहीं, अत्र बोध एवं दोषः भवेत् कदाचित्। स्वजन्यधर्म परगत स्वजन्यधर्म अत्यन्तसजातीय स्वावश्यं भाविधर्मयोगे इति किल अस्ति। तत्र सुखादयः इदानीं स्वावश्यं भाविधर्मदयः स्वीकर्तुं न शक्यते। अतः तद्वत्वमादाय दोषः वक्तुं न शक्यते इत्युच्यते। भवता कः प्रश्नः क्रियते, तर्हि समन्वयः कथं क्रियते? परशब्देन बोधः स्वीकर्तुं शक्यते वा न वा? परशब्देन बोधः स्वीकर्तुं शक्यते वा इति चेत् परशब्देन बोधः स्वीकर्तुं न शक्यते इति इदानीं वक्तव्यम्। बोधः अस्मिन् मतरीत्या बोधः स्वप्रकाशः तस्य तन्निष्ठं प्राकट्यं ज्ञानाधीनं नास्ति। परन्तु प्राकट्य अभ्युपगम्य इदानीम् उच्यते। सर्वतः साधारणेन ब्रूमः, आत्मनः स्वप्रकाशत्वसिद्धान्तः अस्माकम् अस्तु,
अस्माकमस्तु सामान्यतः आत्मना स्वप्रकाशत्वं नास्ति ते मत्वा ब्रह्मः तत्र स्वजन्यधर्म परगत तत्र परशब्देन बोधात् स्वीक्रियते चेत् स्वजन्यधर्म अत्यन्त सजातीयः यः स्वावश्यं भावी धर्मः इत्यनेन प्राकट्यं स्वीकर्तव्यम् परः बुद्धः तत्र स्वजन्यः धर्मः भवता सुखादिः स्वीकृतः तद्धर्म अत्यन्त सजातीयः स्वावश्यं भावी धर्मः सुखादिः न भवति अतः यः धर्मः स्वीक्रियते चेत् एतद् विशेषणद्वयमपि भवति तादृशधर्मः प्राकट्यमेव घटः इति ज्ञानेन बोद्धरी ज्ञातता न जायते किल अयं घटः इति ज्ञानं प्रथमं स्वीक्रियते बोद्धविषयकं ज्ञानं किञ्चित् जातमिति स्वीक्रियते अत्र तु अयं घटः इति ज्ञानं स्वीकृत्य नोच्यते बोद्धरी सुखादिकं जायते इत्युक्ते किल तत् किं ज्ञानमाश्रित्य उक्तम् अयं सुन्दरः चन्दनम् अत्यन्तं गन्धवत् इत्यादि ज्ञानेन बोद्धरी सुखादिकं जायते अयं घटः इति ज्ञानं नास्ति यदि बोद्धारमादाय सौन्दर्यः कर्तव्यः तर्हि एवं सौन्दर्यः कर्तव्यः तत्र तु परगतस्वजने धर्मात्यन्त सजातीय स्वावश्यं भावी धर्मपदेन प्राकट्यं स्वीक्रियते चेत् सौन्दर्यः भवति तत्र सुखादिकं स्वीकर्तुं न शक्यते तत् द्वितीयविषयणं नास्ति द्वितीयविषयणं नास्ति विषयणद्वयमपि ये कुत्रचित् वक्तव्यं चेत् तद्विषयणं तद्भवति प्राकट्यम् अत्र पक्षस्तु तादृशधर्मयोगः स्वावश्यं भावी धर्मयोगः इदानीं पक्षः नास्ति पक्षः तावत् अनुभूति तादृशधर्मयोगे इतरनिरपेक्षा अनुभूतिः इतरनिरपेक्षा तर्हि इतरनिरपेक्ष तादृशधर्म इतरनिरपेक्षत्वं साध्यं तादृशधर्मवत्वे तर्हि तत्र स्वात्यन्तसजातीय अपेक्षा नियमराहिता स्वात्यन्तसजातीय अपेक्षा नियमराहित्यं साध्यम् तद्वत् रूपित्वस्थले पश्यतु रूपित्वं किं करोति रूपे रूपित्वं नापादयति इति किल प्रश्नः तत्रापि परः घटः परगत स्वजन्यधर्म अत्यन्त सजातीयः धर्मः रूपित्वं तत् रूपित्वभाक्त्वे रूपित्वं तु अत्र नास्ति किल रूपे नास्ति किल इति किल साध्यवैकल्यं दृष्टान्ते उक्तम् इदानीं रूपित्वं स्वीकर्तुं न शक्यते रूपित्वं स्वावश्यं भावी धर्मो न तादृशः स्वावश्यं भावी धर्मः कः भवति प्राकट्यं भवति इति कृत्वा सौन्दर्यः कर्तव्यः यद्यपि नित्ये अनुभूतिप्राकट्ये अन्वारूढे अन्यनैरपेक्ष्यमहाप्रोक्ति पर्याप्ता तत्र वदति स्वात्यन्तसजातीयापेक्षा नियमरहिता इत्यस्ति स्वम् अनुभूतिः स्वात्यन्तसजातीय अपेक्षा नियमरहिता इत्युच्यते किल तत्र स्वात्यन्तसजातीय अपेक्षा नियमरहिता इत्यत्र स्वात्यन्तसजातीय इति मास्तु तत्र अपेक्षा नियमरहिता इत्येव उच्यते कुतः अनुभूतेः नित्यायाः यत् प्राकट्यं वर्तते तदपि नित्यम् अनुभूतेः प्राकट्यमपि नित्यम् इति स्वीक्रियते तर्हि नित्ये अनुभूतिप्राकट्ये नैरपेक्ष्यम् एव साधनीयं स्वात्यन्तसजाति इत्यादि कुतः उच्यते न केवलं तत् एतत् सर्वमपि नापेक्षितम् अनुभूतिः प्राकट्यार्थम् इतरनिरपेक्षा केव उच्यताम् नित्यत्वात् तथा नास्ति नित्यत्वात् इत्युक्तौ दृष्टान्तः
अनुभूतिः नित्यत्वात् तत्तत् धर्मस्यापि वितरणैरपेक्षणमस्ति। भवति नित्यत्वादिति वक्तुं न शक्यते खलु। नित्यत्वादित्युक्तौ दृष्टान्तः कः भवति? अद्वैतिमते अनुभूतिव्यतिरिक्तः नित्यपदार्थः न भवति, व्यतिरेक्यनुमानं वक्तव्यम्। व्यतिरेक्यनुमानं तावत् उभयवादिसिद्धं न भवति। अन्यनैरपेक्ष्यं साध्यताम्, इतरनिरपेक्षा इत्येव साध्यताम्। अनुभूतिः प्राकट्यांशे इतरनिरपेक्षा नित्यत्वादिति वक्तुं शक्यते इति अभिप्रायो। तथा वक्तुं शक्यते यदि केवलं व्यतिरेक्यनुमानं भवेत्। तथापि रूपादौ दृष्टान्ते चाक्षुषत्वस्य स्थूलनिष्ठत्वादिसापेक्षतया साध्यवैकल्यं स्यात्। एवम् उच्यते रूपादिदृष्टान्ते चाक्षुषत्वं तु अत्र उच्यते। चाक्षुषत्वस्य स्थूलनिष्ठत्वादिसापेक्षतया महत्त्वसापेक्षतया, स्थूलनिष्ठत्वं नाम नैयायिकभाषया महत्त्वम्। एतेषां भाषया स्थूलनिष्ठत्वम् इति कुतः उक्तमिति चेत् अस्माकं सिद्धान्ते अणुपदार्थः, वेदान्तिनां सिद्धान्ते अणुपदार्थः नाम परिदृश्यमानेषु यत् अत्यन्तं सूक्ष्मं वर्तते तदेव अणु, परन्तु तत् सामान्यतः न दृश्यते। अतः कति स्थूलनिष्ठत्वम् अपेक्षितम् इत्युच्यते। अतः साध्यवैकल्यं स्यात्। दृष्टान्ते रूपादौ साध्यवैकल्यं स्यादिति स्वास्थ्यन्त सजातीय अपेक्षा रहिता इत्युक्तम्। तत्रैव विचारः क्रियते। सर्वांशः त्यक्तव्यः इति एतेन उच्यते। स्वास्थ्यन्त अपेक्षा नियमरहिता इत्युक्तम्। स्वास्थ्यन्त सजातीय अपेक्षा नियमरहिता इत्युक्तम्। अत्र नियमशब्दः कुतः उक्तः? स्वात्यन्तसजातीय अपेक्षा नियमरहिता इत्यस्ति। स्वात्यन्तसजातीय अपेक्षा नियमरहिता इत्यत्र स्वात्यन्तसजातीय निरपेक्षा इत्येव उच्यताम्। स्वात्यन्तसजातीय अपेक्षा नियमरहिता इति अनावश्यकम् इति प्रश्नः। तत्र श्रुतप्रकाशिकायाम् एका रीतिः, तत्त्वटीकायाम् अधिकम् उक्तमस्ति। तत्त्वटीकायां बाधः उक्तः। श्रुतप्रकाशिकाम् अनुसृत्य व्यभिचारः उक्तः। कथमिति चेत् कुठारः परत्र छिन्नत्वम् आपादयति। स्वस्मिन् छिन्नत्वं नापादयति, परन्तु कुठारादिः परत्र छिन्नत्व आपादकः इति कृत्वा हेतुरस्ति। स्वस्मिन् छिन्नत्वार्थम् अन्यापेक्षः न भवति। कुठारः अन्यापेक्षः न भवति। कथं चेत् कुठारः काष्ठं तत्र भेदयति। परत्र छिन्नत्व आपादकत्वरूप हेतुमति कुठारे तादृश छिन्नत्व सजातीय छिन्नत्व वत्वे स्वात्यंत सजातीय अपेक्षा नियमरहिता नास्ति। नियमशब्दः मास्तु, स्वात्यंत अपेक्षा रहिता नास्ति। स्व अत्यंत सजातीय तावत् कुठारान्तरं
कुठारान्तरेण छेदनं भवति। कुठारस्य कुठारान्तरेण छेदनं भवेत्। स्वात्यन्त अपेक्षा रहिता इति वक्तुं न शक्यते। एवञ्च साध्यं नास्ति, साधनमस्ति इति व्यभिचारः। तदर्थं नियमरहिता इत्युक्तम्। अयम् आशयः कदाचित् अत्यन्तविजातीय अपेक्षत्वमपि अस्ति, कदाचित् अत्यन्तसजातीय अपेक्षत्वमपि अस्ति। स्वात्यन्तसजातीय अपेक्षा राहित्यं साध्यम्। स्वात्यन्तसजातीय अपेक्षा स्वात्यन्तसजातीय अपेक्षा कदाचित् स्यात्। कुठारः कुठारान्तरेण छिद्यते, परन्तु कुठारान्तरेणैव कुठारः छिद्यते इति नास्ति किल। अतः नियमरहितत्वमस्ति। स्वात्यन्तसजातीय अपेक्षा नियमरहितत्वम् इत्युक्तौ साध्यं तत्र भविष्यति, अन्यथा साध्यवैकल्यं भविष्यति। साध्यवैकल्यं भविष्यति हेतुरस्ति चेत् व्यभिचारः। इदम् उक्तमस्ति श्रुतप्रकाशिकायाम्। एतस्य एवम् उच्यते, अग्नेः क्षुद्राः विस्फुलिङ्गाः विच्चरन्ति, एवमेव अस्मादात्मनः सर्वाणि भूतानि इति श्रुतिः वर्तते। अनेन वाक्येन किं ज्ञातं? जीव तज्ज्ञानभेदकल्पना लभ्यते। अनेन जीवतज्ज्ञानभेदसिद्धिः भवति। अनुमान एवञ्च व्यावहारिकभेदकल्पना भवतु परमते। जीवः व्यावहारिकः भवतु, तत् ज्ञानानि परस्परं भिन्नानि व्यावहारिकानि भवन्तु। एवं व्यावहारिकभेदः वर्तते। तत्र बाधः अनुमानगम्ये गुरुज्ञाने बाधः। अनुमानगम्यं भवति गुरुज्ञानं। गुरोः ज्ञानम् अस्ति इति अनुमानेन गम्यते। तत्र गुरुज्ञानस्य स्वप्रकाशत्वं नास्ति किल। अन्यज्ञानविषयत्वम् आगच्छति किल। अन्यज्ञानविषयत्वम् आगच्छति किल गुरुज्ञाने इति प्रश्नः। अतः बाधः। समाधानं किम् चेत् गुरुज्ञानस्य अन्यज्ञानविषयत्वम् आगच्छति चेत् इतरज्ञान अपेक्षा नियमो नास्ति। गुरुज्ञानम् अन्यज्ञानविषयः भवति चेदपि सर्वथा तस्य ज्ञानं परज्ञानविषयः एवेति नास्ति। गुरुज्ञानं स्वप्रकाशमपि भवति किल। अतः इतरापेक्षा नियमः नास्ति। नियमशब्दः प्रयुक्तः। अत्यन्तसजातीय इति दलमस्ति। अत्यन्तसजातीय इति शब्दस्य कोऽर्थः चेत् येन आकारेण निर्देशः इदानीं कृतः तेन आकारेण साजात्यं वक्तव्यम्। तेन आकारेण साजात्यं वक्तव्यम्। इदानीं पश्यतु, अनुभूतिः स्वात्यन्तसजातीय अपेक्षा नियमरहिता इत्युक्तौ अनुभूत्यन्तर अपेक्षा नियमरहिता इत्येव अर्थः। अनुभूति तावत् करणकलापम् अपेक्षेत। अनुभूतिः स्वसामग्रीम् अपेक्षेत।
सामग्री विना अनुभूतिर्न भवति, तां सामग्रीं विना अनुभूतावत् प्राकट्यं न भवेदेव। अतः सामग्र्याद्यपेक्षा न निरुध्यते, अनुभूत्यन्तर अपेक्षा निरोधः क्रियते। ज्ञातं वा? इतः परं हेतौ विचारः क्रियते। स्वविसजातीये स्वानन्तरकालोत्तरकाल अनुवृत्ति रहित धर्म हेतुत्वात्। अत्र गणद्वयमेव मुख्यम्। स्वविसजातीये स्व अनन्तरकाल अनुवृत्ति रहितः धर्मः इति कुतः उक्तम्? स्वविसजातीये धर्म हेतुत्वात् इति वक्तुं शक्यते किल। स्व अनन्तरकाल उत्तरकाल अनुवृत्ति रहित धर्म हेतुत्वात् कुतः उक्तम्? तत्र वदति स्वविसजातीये इति अनुक्तौ द्रव्यं स्वसजातीये द्रव्यान्तरे संयुक्तत्व हेतुः भवति। द्रव्यद्वयमस्ति, इदं द्रव्यं स्वसजातीये द्रव्यान्तरे संयुक्तम् इति व्यवहारं प्रति वा संयुक्तत्वधर्मं प्रति वा कारणं भवति वा? परन्तु स्वस्य संयुक्तत्वे द्रव्यान्तरापेक्षा भवति, नियमेन द्रव्यान्तरापेक्षा भवति। स्वस्य संयुक्तत्वे नियमेन द्रव्यान्तरापेक्षा भवति। ज्ञातं वा? तदेव उच्यते अत्र। एवञ्च व्यभिचारः भवति। अतः स्वविसजातीये इत्युक्तौ द्रव्यान्तरे संयुक्तत्व रूपधर्म हेतुत्वम् अत्र अस्ति चेदपि स्वविसजातीये तादृशधर्म हेतुत्व रूप हेतुः द्रव्ये नास्ति इति कृत्वा साध्याभावेपि हेतोरपि अभावात् न व्यभिचारः। अत्र स्वानन्तरकाल उत्तरकाल अनुवृत्ति रहित धर्म हेतुत्वात् इत्युक्तम्। अत्र स्वानन्तरकालोत्तरकाल इति अनावश्यकं भाति। स्वानन्तरकाल अनुवृत्ति रहित इति वक्तुं शक्यते। पश्यामः अत्र स्वविसजातीये धर्म हेतुत्वात् इत्युक्तौ पिता स्वविसजातीये पुत्रे पुत्रत्वमिति धर्मं प्रति कारणं भवति। स्वविसजातीये पुत्रत्वरूपधर्म हेतुत्वं पितरि अस्ति, परन्तु स्वस्मिन् पुत्रत्वे पितृन्तरापेक्षा निरपेक्षः इति वक्तुं न शक्यते। इति कृत्वा साध्यं तत्र नास्ति, हेतुरस्ति इति विचारः। अतः एवं उक्तमस्ति अनुवृत्तिरहितधर्म इति। स्वानन्तरकाले अनुवृत्तिरहितधर्म हेतुत्वात् इत्युक्तम्। इदं पुत्रत्वं स्व अनन्तरकाले अनुवृत्तिरहितधर्मः न, पिता अस्ति, तदा अनन्तरकाले तस्य मरणं जातं, ततः परमपि तत्र पुत्रत्वं गच्छति वा? तस्य पुत्रत्वेनैव व्यवहारः वर्तते। तदेव उच्यते अत्र। अतः किं कर्तव्यम् इत्युक्तौ स्वानन्तरकाल अनुवृत्तिरहित इति वक्तव्यम्। पुत्रत्वरूपधर्मः
स्वानन्तरकाल अनुवृत्तिरहितः धर्मः नास्ति। एवमेव द्रव्यांतरे छिन्नत्व आपादके द्रव्यांतरेण छेद्ये द्रव्ये व्यभिचार द्रव्यांतरे छिन्नत्व आपादकं द्रव्यं चेत् एकं काष्ठम् इदं काष्ठं द्रव्यांतरे स्वविसर्जातीये कस्मिंश्चित् खाद्यविशेषे छिन्नत्वम् आपादयति, परन्तु तस्मिन् छिन्नत्व आपादके काष्ठे छिन्नत्वार्थं किं कर्तव्यं? पदार्थान्तरम् अपेक्षणीयम्। अतः व्यभिचारः इति पृष्टः। तत्रापि एवमेव उच्यते। तत्र स्वानन्तरकाल अनुवृत्तिरहितधर्मः ग्राह्यः। अत्र तु छिन्नत्वं स्वानन्तरकालेपि अनुवृत्तिमान् धर्मः। छिन्नत्वं भवति चेत् छिन्नत्वम् अनुवर्तते एव। काष्ठे गते लघुकाष्ठेन अत्यन्तं तत्र सूक्ष्मेण किं क्रियते? केनचित् खाद्यविशेषः मैसूरुपाक् तस्य छिन्नत्वं सम्पाद्यते। तदनन्तरं तत् काष्ठम् अस्ति किल, तत् अन्येन छिन्नं भवति। तादृशस्थलं स्वीकृत्य अत्र विचारः कर्तव्यः। एवं दलप्रयोजनं सामान्यतः उक्तं। स्वानन्तरकाल उत्तरकाल अनुवृत्ति इति पङ्क्तिरस्ति। स्वानन्तरकालोत्तरकाल इति अनावश्यकं भवति। स्वानन्तरकाल अनुवृत्ति इति उच्यते। द्वितीय हेतुरपि एवमेव परिष्करणीयः। व्यवहारः तत्र अन्तर्गतः। स्वसम्बन्धात् अर्थान्तरे तद्धर्म व्यवहारहेतुत्वादिति हेतुनिर्देशः कृतः। तत्र यस्मिन् क्षणे अथवा स्वानन्तरकाल उत्तरकाल अनुवृत्ति अस्ति किल, तस्य प्रयोजनं तु एवं वक्तुं शक्यते। ज्ञानेन ज्ञातता जन्या स्वानन्तरकाल अनुवृत्तिरहितधर्मः इत्युक्तौ ज्ञाततापि स्वीकर्तुं न शक्यते। स्वानन्तरकाले अनुवृत्तः सः धर्मः। अतः स्वानन्तरकाल उत्तरकाल अनुवृत्तिरहित इत्युक्तम्। सेयं स्वप्रकाश अनुभूत नित्या च प्रागभावात् व्यभावात् सेयं स्वप्रकाश इत्युक्तम्। इदानीं स्वप्रकाशत्वं सिद्धं किल। स्वप्रकाशत्वं नाम अनन्याधीनं प्रकाशत्वम्। सेयं स्वप्रकाश स्वयं प्रकाश अनुभूति नित्या च। सेयं स्वप्रकाश स्वयं प्रकाश अनुभूतिः नित्या च इत्यत्र स्वयं प्रकाशत्वम् उद्देश्य विशेषम्। स्वयं प्रकाश अनुभूतिः नित्या च भवति। स्वयं प्रकाशत्वम् अस्मिन् वाक्ये विधेयं नास्ति। प्रागभावात् व्यभावात्। प्रागभावः ध्वंसः नास्ति। यस्य प्रागभावः नास्ति, यस्य ध्वंसः नास्ति, सः नित्यः एव भवति। अस्तु, प्रागभावः नास्ति इति कथं ज्ञायते इति चेत् तत्र उच्यते न हि अनुभूते स्वतःसिद्धायाः प्रागभावः स्वतः अन्यतः वा अवगन्तुं शक्यते इति ग्रन्थः। स्वतःसिद्धत्वादेव प्रागभावः नास्ति। स्वतःसिद्धत्वं नाम स्वप्रकाशत्वं। पश्यन्तु, युक्तिः कथमस्ति। स्वप्रकाशत्वं नित्यत्वे हेतुः इति
स्वप्रकाशं भवतु अनित्यं भवितुमर्हति। प्राभाकरमते ज्ञानं स्वप्रकाशम् अनित्यमेव भवति, परन्तु अद्वैतिनः वदन्ति ज्ञानं स्वप्रकाशम् अत एव नित्यम्। कारणं वदन्ति स्वप्रकाशम् इदं ज्ञानम् इति उक्तम्। अनुभूते प्रागभावः अस्ति चेत् केन ज्ञातव्यम्? स्वेन ज्ञातव्यं वा स्वभिन्नेन ज्ञातव्यं वा? तत्र अनुभूतिः स्वप्रागभावं नावगमयति। कुतः? अनुभूतिः स्वस्याः प्रागभावः अस्ति इति स्वसमानकालं कथम् अवगमयति? अनुभूतिः यदा अस्ति तदानीं स्वप्रागभावम् अनुभूतिः नावगमयति। स्वप्रागभावं वा स्वध्वंसं वा नावगमयति। कुतः? विषयाभावात्। विषयः अस्ति चेदेव अवगमयेत्। विषयः नास्ति इति कृत्वा अनुभूतिः स्वसत्ताकारे स्वप्रागभावं स्वध्वंसं वा नावगमयति। यदि अनुभूतिः नास्ति, असति अनुभूतिः कथं कञ्चित् पदार्थम् अवगमयेत्? ज्ञायते वा? अनुभूतिः अस्ति चेत् स्वप्रागभावादिरूपविषयः नास्ति इति कृत्वा विषयाभावात् नावगमयति। अनुभूतिर्नास्ति चेत्, प्रमाणमेव नास्ति चेत् कथं विषयवैशिष्ट्यं वक्तुं शक्यते? इदं तु सर्वेणापि ज्ञायते, अद्वैतिनापि ज्ञायते। अनन्तरम् एकः प्रश्नः स्थाप्यते, अन्यतः अवगन्तुं शक्यते। नैयायिकः ज्ञानप्रागभावः अस्ति इति वदति, अन्यज्ञानेन किल वदति? कश्चित् विविदिषुः वर्तते, बुभुत्सुः वर्तते, सः मम ज्ञानं भविष्यति, अहं शास्त्रं पठेयं, शास्त्रं पठिष्यामि, मम ज्ञानं भविष्यति इति ज्ञानप्रागभावं स्वज्ञानेन विषयीकरोति। तज्ज्ञानमन्यत्, प्रागभावप्रतियोगिभूतं ज्ञानं तु अन्यत्। प्रागभावप्रतियोगिभूतं ज्ञानं शास्त्रज्ञानं। तद्विषयकं प्रागभावविषयकं ज्ञानम् इदानीन्तनं ज्ञातं वा? एवञ्च अनुभूतिः स्वप्रागभावं नावगमयति इति तु सत्यं। ज्ञानान्तरं तु अवगमयितुं शक्नोति किल इति चेत् अनुभूतेः अनन्यगोचरत्वात् इदमेव स्वारस्यम्, अद्वैतसारः। अनुभूतिः अनन्यगोचरः। गोचरशब्दः नित्यपुल्लिङ्गः इति स्थितिः। गोचरः इत्तु घञन्तशब्दः सर्वोऽपि नित्यपुल्लिङ्गः, परन्तु गोचरम् इति प्रयोगः भगवदैव प्रयुक्तः वर्तते। शास्त्रान्तरे मया दृष्टं गोचरम् इति प्रयोगः। नापि अन्यतः अवगन्तुं शक्यते। अनुभूतेः अनन्यगोचरत्वात्, अनुभूतेः अनन्यप्रकाशत्वं स्वीक्रियते। किं नाम सुप्रकाशत्वम्? अन्याधीनप्रकाशत्व अभावः। सुप्रकाशत्वं नाम स्वविषयकत्वं, विषयतायाः भेदव्याप्यत्वात्, भेदस्य च निराकृतत्वात् सुप्रकाशत्वं न स्वविषयकत्वरूपं, किन्तु स्वप्रकाशत्वम् अन्याधीनप्रकाशत्व अभावः। एवञ्च अन्याधीनप्रकाशत्वम् अनुभूतेः नास्ति चेत् अनुभूतिप्रागभावः इति वा अनुभूतिर्भविष्यति इति वा प्रागभावविषयकं ज्ञानं कथं भविष्यति? तदेव वदति अस्य प्रागभावं साधयत् प्रमाणं। साधयत् प्रमाणं नाम विषयीकुर्वत् प्रमाणम् इत्यर्थः। विषयीकुर्वत् प्रमात्मकं ज्ञानम् अनुभूतिः इयमिति विषयीकृत्य तदभावं विषयीकुर्यात्। स्वतःसिद्धत्वेन इयमिति विषयीकार अनर्हत्वात्। स्वतःसिद्धत्वेन
अनन्याधीन प्रकाशत्वेन इयमिति विषयीकार अनर्हत्वात् विषयत्व अभावः भवति। इयम् इति विषयीकारः न भवति सुतसिद्धत्वादेव। सुतसिद्धत्वात् अन्याधीन प्रकाशत्वाभावात् किं भवति? इयमिति विषयीकारः न संभवति। इयमिति इति उल्लेखमात्रं, विषयत्वं न भवति। विषयत्वं न भवति इत्येतत् अत्रैव तात्पर्यम्। न तत्प्रागभावः अन्यतः शक्यावगमः। अतः अस्याः प्रागभावाभावात् उत्पत्तिर्न शक्यते वक्तुमिति। प्रागभावः नास्ति, अतः उत्पत्तिर्वक्तुं न शक्यते। उत्पत्तिप्रतिबद्धाश्च अन्येपि भावविकाराः न सन्ति। उत्पत्तिप्रतिबद्धानाम् उत्पत्तिव्याप्याः इत्यर्थः। उत्पत्तिव्याप्याः अन्ये भावविकाराः। तत्र किं भवति? उत्पत्तिः नास्ति चेत् नाशः अपि नास्ति। तत्र यस्तदास्ति इति केवलम् इति भावविकाराः इत्यत्र अस्ति जायते, अस्ति जायते, वर्तते, एवं षट् श्लोकः वर्तते। श्लोकम् अपक्षयविनाशाभ्यां परिणामवृद्धिजन्मभिः इति अयं श्लोकः पुराणश्लोकः। अपक्षयः, विनाशः, परिणामः, वृद्धिः, जन्म, अनन्तरम् अस्तित्वम्। तत्र षड्भावविकाराः इति। तत्र जन्म इति अस्ति। पश्यतु, जन्म नास्ति चेत् तत्सहिताः तद्व्याप्याः अन्येपि विकाराः तत्र न सन्ति। अस्तित्वमस्ति। अस्तित्वम् इति कश्चन भावविकारः अन्यः। अस्तित्वं नाम नित्यत्वम् इति विग्रहः। तादृश अस्तित्वं न भवति। यस्तदास्ति इति केवलं तत्र भवति। यस्तदास्ति इति केवलम् इति तु आत्मविषये उच्यते। मज्जितः शक्यते वक्तुं यस्तदास्ति इति केवलम् इति पूर्णश्लोकः। अपक्षय विनाशाभ्यां परिणाम वृद्धि जन्मभिः इत्यस्ति। तत्र अन्यदपि अस्ति। अस्तित्व सदृशम् इति अस्ति। मया सम्यक् दृष्ट्वा उच्यते। अनन्तरम् अयमेव श्लोकः अत्र मूलश्लोकः। अग्रे आगमिष्यति। श्रुतिस्मृतिघट्टे आगच्छति। अनुत्पन्नेयमनुभूतिः आत्मनि नानात्वमपि सहते व्यापकविरुद्धोपलब्धे। तत्र इयम् अनुत्पन्ना अनुभूतिः। कथं तत्र रचयति पङ्क्तिं भगवान्? स्वप्रकाश अनुभूतिः नित्या इति। नित्या इति कथनकाले अन्ते किं समापितम्? उत्पत्तिः नास्ति इत्युक्तम्। उत्पत्तिप्रतिबद्धाश्च अन्ये भावविकाराः न सन्ति इति। तत्र तात्पर्यम् उत्पत्तिः नास्ति इति कथने एव। उत्पत्तिर्नास्ति चेत् नित्यत्वम् आगच्छति तावदेव। अनुत्पन्नत्वम् उक्तं किल? अनुत्पन्नत्वेन उक्ता इयम् अनुभूतिः एकैव भवति। आत्मनि नानात्वमपि न सहते। आत्मनि स्वस्मिन् स्वस्यां नानात्वमपि न सहते इति। नानात्वमपि न सहते इत्यस्य कोऽर्थः इति चेत् स्वप्रतियोगिवृत्तित्व स्वानुयोगिवृत्तित्व उभयसम्बन्धेन भेदविशिष्टान्य इत्यर्थः। आत्मनि नानात्वमपि न सहते इत्यस्य भेदविशिष्टान्य अनुभूतिव्यक्तिः एकैव वर्तते। द्वितीया अनुभूतिव्यक्तिः नास्ति। हेतुः व्यापकविरुद्धोपलब्धेः इति।
व्यापक विरुद्धस्य उपलब्धेः व्यापकं किम् उत्पन्नत्वम् नानात्वमपि न सहते इत्युक्तं किल नानात्वं व्यापकम् उत्पन्नत्वं तद्विरुद्धम् अनुत्पन्नत्वम् अत्र उपलभ्यते पंक्ति सौम्यः किञ्चित् क्लिष्टः व्यापक विरुद्ध उपलब्धेः व्यापकम् इत्युक्तं कस्य व्यापकम् इति प्रश्नः भवति तदर्थम् अनुमानं स्पष्टीकर्तव्यम् अनुभूतिः भेदविशिष्टान्य भेदविशिष्टान्य इत्यस्य नानात्वा भाववति इत्यर्थः किल अनुभूतिः नानात्वा भाववति नानात्व व्यापक उत्पन्नत्व विरुद्ध धर्मवत्व उपलब्धेः इति तु प्रमाणकथनं भाष्यपङ्क्तौ यत्र यत्र उपलब्धिः इति शब्दः भवति तत्र उपलब्धिः न हेतुकोटौ अन्तर्भवति उपलब्धेः इति कथनं प्रमाणकीर्तनपरम् तथा च नानात्व व्यापक उत्पन्नत्व विरोधी धर्मवत्वादित्यर्थः उत्पन्नत्व विरोधी धर्म कः अनुत्पन्नत्वमेव न हि अनुत्पन्नं नानाभूतं दृष्टम् न हि अनुत्पन्नं नानाभूतं दृष्टम् इति पंक्तिः एवं व्याख्येय अनुत्पन्नं नानाभूतं न दृष्टम् इति किल अन्वयः अनुत्पन्नं नानाभूतं न दृष्टम् इत्यनेन किम् उच्यते व्याप्तिः उच्यते हेतुकः अत्र अनुत्पन्नत्वम् अनुभूतिः भेदविशिष्टान्याम् अनुत्पन्नत्वात् न हि अनुत्पन्नं नानाभूतं दृष्टम् इत्यनेन किम् उच्यते अनुत्पन्नं नानाभूतं न हि दृष्टम् इत्युक्तौ हि शब्दः हेतुपरः हि यतः अनुत्पन्नं नानाभूतं न दृष्टम् एवञ्च नानात्वाभावं प्रति अनुत्पन्नत्वं हेतुः तत्र उच्यते इतः परम् इयं पंक्तिः किमर्थः व्यापकविरुद्धोपलब्धे इत्युक्तं किल तावता इयं पंक्तिः किमर्थः इति चेत् यत् नाना तत् उत्पन्नम् इति व्यभिचारः नास्ति इति प्रतिपादयति अनेन ग्रन्थेन उक्तवान् अन्यथा इयं पंक्तिः अनावश्यकी न हि अनुत्पन्नं नानाभूतं न हि अनुत्पन्नं नानाभूतं दृष्टम् अनुत्पन्नं नानाभूतं अदृष्टम् इति कथनेन अनुत्पन्नत्ववति नानात्वं न दृष्टम् इत्युक्तौ नानात्वाभावाभाववति अनुत्पन्नत्वं कुत्रापि न दृष्टम् व्यभिचार अनुपलब्धिः उच्यते अनेन ग्रन्थेन अन्यथा अयं ग्रन्थः नापेक्षितः ज्ञायते वा यत्र यत्र अनुत्पन्नत्वं तत्र तत्र नानात्वाभावाभावः न हि अनुत्पन्नं नानाभूतं दृष्टम् इत्यनेन किम् उच्यते नानात्वाभावाभाववति नानात्ववति कुत्रापि अनुत्पन्नत्वं न दृष्टम्
व्यभिचार अनुपलम्भः उच्यते। उपरि तत्र एतावत्पर्यन्तम् अनुमानेन तत्र भेदविशिष्टान्यत्वं साधितम्। इतः परम् अन्वयी हेतुः उच्यते। रूपभेदादीनाम् अनुभाव्यत्वेन रूपादेयदिव अनुभूतिधर्मत्वं न सम्भवति। भेदाः अनुभूतिधर्मान् न भेदाः अनुभूतिधर्माः न अनुभाव्यत्वात् रूपादिवत् भेदाः अनुभूतिधर्माः न अनुभाव्यत्वात् रूपादिवत्। अनुभाव्यं नाम ज्ञानविषयः इत्यर्थः। आदिशब्देन विकाराः ग्राह्याः भेदादीनाम् इत्यस्ति किल। आदिशब्देन विकाराः ग्राह्याः। एते विकाराः यतः अनुभाव्याः अत एव रूपादिवत् एतेषाम् अनुभूतिधर्मत्वं नास्ति। अतः अनुभूते अनुभवस्वरूपत्वात् एव अन्योपि कश्चित् अनुभाव्यो नास्या धर्मः। अनुभूते अनुभवस्वरूपत्वात् एव अन्योपि कश्चित् अनुभाव्यः अस्याः धर्मः नास्ति। अनुभूते अनुभवस्वरूपत्वादेव अन्योपि कश्चित् अनुभाव्यः अस्याः धर्मः नास्ति। ज्ञातं वा? अनुभूतिः अनुभाव्यधर्मरहिता अनुभूतित्वात् इति अनुमानम् अत्र योक्षितम्। अनुभूतिः अनुभाव्यधर्मरहिता अनुभूतित्वात् इति अनुमानम् अत्र योक्षितम्। अतः इत्यनेन कथं विवक्षितम् इति चेत् भेदादयः अनुभाव्यत्वेन अनुभूतिधर्माः न भवन्ति इत्युक्तम्। अयमेव भिन्नेन वचसा उच्यते अनुभूतिः अनुभाव्यधर्मरहिता अनुभूतित्वादिति। इयं व्यतिरेक्यनुमानम्। अनुभूतिः अनुभाव्यधर्मरहिता अनुभूतित्वादिति। यः अनुभाव्यधर्मवान् सः अनुभूति भिन्नो भवति घटादिः। यतः निर्धूतनिखिलभेदा संवित् अतएव नास्त्याः स्वरूपातिरिक्तः आश्रयः ज्ञाता नाम कश्चित् अस्ति इति स्वप्रकाशरूपा सैव आत्मा इति ग्रन्थः। अनुभवः अनुभूतिः समानार्थकत्वेन प्रयुज्यते। अनुभवविषयत्वं तत्र भेदादीनां प्रत्यक्षविषयत्वं नास्ति। अनुभवविषयत्वं भेदादीनाम् अस्ति किल। अनुभाव्यत्वं तु अस्ति किल। प्रत्यक्षविषयत्वं नास्ति भेदादीनां प्रत्यक्षविषयत्वम् अस्ति किल। घटपटादयः भेदः रूपादयः भेदाः तेषां प्रत्यक्षविषयत्वं नास्ति वा। स्वरूपमेव प्रत्यक्षविषयः भेदादीनां तु भ्रान्तिमात्रविषयकत्वम्। सः कश्चित् पक्षः। तत्र प्रत्यक्षशब्देन उक्तम् अद्वैतसम्मतं प्रत्यक्षम्। तद् सन्मात्रविषये भेदाः भ्रान्तिकल्पिताः इति। अत्र अनुभवशब्देन तथा नोच्यते। सामान्यतः अनुभाव्यत्वम् इत्यनेन अनुभाव्यत्वम् इत्यत्र अनुभवशब्देन ज्ञानमात्रं गृह्यते। अत्र कश्चित् प्रश्नः भवति। अद्वैतिनः अनुभूतिः इत्यनेन चैतन्यं वदन्ति। घटादयः अनुभवविषयाः इति उच्यते किल। तत्र अनुभवशब्दिताः ये वर्तन्ते ते ब्रह्मस्वरूपाः वा तथा विवक्षितं वा इत्यादिकं तत्र चिन्तनीयम् इति नास्ति। भाष्यकार अनुवादः तावदेव वर्तते विवरणग्रन्थानुसारे अनुवादः। तर्हि कथं भाष्यकारैः एवम् अनुवादः कृतः। घटपटादीनां
ग्राहकं यत् ज्ञानं तत् ब्रह्मस्वरूपं नास्ति किल तेषां पक्षे, तर्हि कथं भाष्यकारैः सर्वत्र अनुभवशब्दः प्रयुज्यते? घटपटादिविषयकं ज्ञानमपि अनुभवः इति उच्यते, चैतन्यमपि अनुभवः इति उच्यते, कथम् इति चेत् तैः तथा उक्तमेव भाष्यकारैः तत्र अनुज्यते। यतः निर्धूतनिखिलभेदा संवित्, इदानीं किं जातं? संवित्रीत्या, संवित् स्वभिन्नरहिता, स्वभिन्नरहिता इत्युक्तौ सजातीय विजातीय स्वगतभेदरहिता, सा तस्याः सर्वांशेन भेदराहित्यम् अस्माभिरुक्तम्। भेदराहित्ये सति तस्य ज्ञातापि नास्ति, अनुभवस्य आश्रयः कश्चित् ज्ञातापि नास्ति। अत एव नास्याः स्वरूपातिरिक्तः आश्रयः ज्ञाता नाम कश्चित् अस्ति इति। स्वप्रकाशरूपा सैव आत्मा, ज्ञातं वा? स्वप्रकाशरूपा सैव आत्मा इति। इदानीं किम् अत्र अभिप्रेतम् इति प्रश्नः। तार्किकाः वदन्ति अनुभूतिः नाम अनुभवः, ज्ञानं, तदाश्रयः कश्चित् आत्मा अस्ति, स एव ज्ञाता इति। एतदुच्यते अनुभूतिभिन्नपदार्थः कोऽपि नास्ति चेत् अनुभूतिरेव आत्मा। अत एव नास्याः स्वरूपातिरिक्तः आश्रयः ज्ञातानां कश्चित् अस्ति इति। स्वप्रकाशरूपा सैव आत्मा। अत्र अनुभूतिः न आत्मा, अनुभूतिः आत्मा इत्युच्यते। अत्र संविदन्यत्वादेव हेतोः, संविदन्यत्वादेव हेतोः नैयायिकाद्यभिमतस्य आत्मनः निषेधः जातः। संविदेव आत्मा, तदपेक्षया अन्यः आत्मा नास्ति इत्युक्तम्। स्वप्रकाशत्वं निर्गुणत्वञ्च संविधि लब्धम्। एवञ्च स्वप्रकाशत्वं निर्गुणत्वञ्च संविदः यदुच्यते तत् आत्मधर्मः, आत्मस्वभावः। धर्मः इति शब्दः मास्तु। निर्गुणत्वं स्वप्रकाशत्वञ्च अभावस्वरूपम्, अतः धर्मः इति न वक्तव्यम्, आत्मस्वभावः। श्रुतौ आत्मशब्दः प्रयुक्तः। श्रुतौ आत्मशब्देन संविदेव प्रत्यभिज्ञायते। आत्मा, श्रुतिसिद्धः आत्मा संविदेव। श्रुतौ आत्मा संवित्वेन प्रत्यभिज्ञायते इति अभिप्रायः। चैतन्यम् आत्मा निर्विशेषत्वात् चैतन्यत्वात् इत्यनुमानम् अत्र विवक्षितम् इति तत्त्वटीकायाम् उक्तम्। अत्र वदति अजडत्वेनापि संविदः आत्मत्वं सिद्ध्यति इति। पूर्वं किम् उक्तं? निर्गुणत्वात् धीत्वाच्च संविदः आत्मत्वं सिद्ध्यति इत्युक्तम्। इदानीम् अजडत्वादपि संविदः आत्मत्वं सिद्ध्यति इत्युच्यते। अजडत्वाच्च अनात्मत्वं व्याप्तं जडत्वं संविधि व्यावर्तमानम् अनात्मत्वमपि हि संविदः व्यावर्तयति। पश्यतु, यत्र यत्र अजडत्वं वर्तते तत्र तत्र आत्मत्वं कथम् इति चेत् संविधि अजडत्वमस्ति, जडत्वं तावत् अनात्मत्वं व्याप्यम्। अनात्मत्वं व्याप्तम् इति अस्ति किल,
अनात्मत्व व्यापकम् इत्यर्थः। तत्र सुतप्रकाशिकायाम् अस्ति इति मन्ये तत्र व्याप्तम् इत्यत्र तप्रत्ययः भवति किल, कर्तरिक्तः इति। अत्र स्वामिभिः एवम् उक्तमस्ति, अनात्मत्वं व्याप्तम् इत्यस्य अनात्मत्वं व्याप्तं यस्य तत् इति व्याख्यानम् इष्टमिति भाति। अनात्मत्वे व्याप्ये व्याप्तव्यापकम् इत्यर्थः इति तत्त्वटीका। परन्तु कर्तरिक्तः इति अत्र लिखितमस्ति। मम तु एवं भवति, अनात्मत्वं व्याप्तं जडत्वम् इत्यस्ति किल, अनात्मत्वं व्याप्तकं जडत्वम् इति क्रियते चेत् जडत्वं तावत् अनात्मत्वं व्यापकम् इति लभ्येत। कर्तरिक्तः इति चेत् कर्तरिक्तः इत्यस्य स्वीकारे व्याप्ता इति लभ्यते, व्याप्तृत्वं लभ्यते, व्याप्ति आश्रयः इति लभ्यते। अतः कर्तरिक्तः इति क्लेशावः इति भाति, व्याप्त्याश्रयः इति भवति। व्याप्तिनिरूपकं हि व्यापकं। तत्र कर्तरिक्तः स्वीक्रियते इत्यस्ति। कर्तरिक्तः स्वीक्रियते चेत् व्याप्त्याश्रयः इति किल लभ्यते, व्याप्त्याश्रयस्तु व्याप्यः किल इति प्रश्नः भवेत्। परन्तु सुतप्रकाशिकायाः स्वामिनां च अभिप्रायः कः, कर्तरिक्तः इति उभाभ्याम् उक्तं किल चेत् तेषाम् आश्रयः व्याप्तिः इति वि पूर्वक आप्लुधातुः, वि उपसर्ग वि पूर्वक आप्लुधातुः, तस्य धातोः कः अर्थः, व्याप्तिः अर्थः। कर्तृत्वञ्च व्याप्त्याश्रयत्वं, व्याप्त्याश्रयत्वं हेतौ अस्ति इति अस्माभिः चिन्त्यते। व्याप्त्याश्रयत्वञ्च व्याप्तिकर्तृत्वं व्याप्त्याश्रयत्वम् इत्युच्यते। यत् व्यापकं भवति तदेव व्याप्त्याश्रयः। व्याप्नोति, व्याप्नोति इति प्रयोगः व्यापके एव भवति। व्याप्नोति इति प्रयोगः व्यापके एव स्वरसः। अतः कर्तरिक्तः इति श्रुतप्रकाशिकायाम् अर्थतत्त्वटीकायां च उक्तमस्ति। कर्तरिक्तः इति कथनकाले सूत्रमस्ति वा इति प्रष्टव्यम्। सूत्रमस्ति वा इति द्रष्टव्यम्। सूत्रं तु कर्तरिक्तः इति विषये केषुचित् धातुषु कर्तरिक्तः भवितुमर्हति। गत्यर्थकधातुस्थले, गत्यर्थकबुद्ध्यर्थकधातुस्थले कर्तरिक्तः भवति। आप्लुधातुः तदन्तर्गतः इति कृत्वा कर्तरिक्तः इति कथने अनुवृत्तिरपि नास्ति। अनात्मत्वव्यापकं जडत्वं, व्यापकाभावात् जडत्वाभावात् अनात्मत्व अभावोऽपि सिद्ध्यति। व्यापकाभावात् व्याप्याभावात् संविधि व्यावर्तमानम् इदं जडत्वम् अनात्मत्वमपि संविधि व्यावर्तयति। व्यापकं जडत्वं व्यावर्तमानं व्याप्यम् अनात्मत्वमपि व्यावर्तयति इति स्थितिः। अत्र पृच्छति पूर्वपक्षी अद्वैतिमतमेव प्रचलति। ननु च अहं जानामीति ज्ञातृता प्रतीतिसिद्धा नैवम्। अहं जानामि इति ज्ञातृता प्रतीतिसिद्धा वर्तते। प्रतीतिसिद्धा वर्तते। इदमस्ति स्वारस्यम्। अहं जानामि इति ज्ञातृता प्रतीतिसिद्धा वर्तते। अहं जानामि इति ज्ञातृता प्रतीतिसिद्धा वर्तते। तर्हि
इदं ज्ञातृत्वम् अहमर्थे कुतः भवता निषिध्यते? ज्ञाता नाम कश्चित् नास्ति इति। आत्मा अस्ति, स च आत्मा संविदेव, ज्ञातृत्वं संविदः नास्ति। परन्तु लोके अहं जानामि इति अनुभवः व्यवहारश्च दृश्यते। अहं जानामि इति अनुभवः व्यवहारश्च दृश्यते इति वदामि किल, तत्र कथं ज्ञानापेक्षया भिन्नः ज्ञाता सिद्ध्यति इति प्रश्नः। यदि ज्ञानमेव आत्मा, ज्ञानापेक्षया केऽपि न स्यात्, अनन्तरकाल उत्तरकाल अनुवृत्ति रहित धर्म हेतुत्वादित्युक्तम्। अत्र स्वानन्तरकालोत्तरकाल इति अनावश्यकं भाति। स्वानन्तरकाल अनुवृत्ति रहित इत्येव वक्तुं शक्यते। पश्यामः, अत्र स्वविसजातीये धर्महेतुत्वादित्युक्तौ पिता स्वविसजातीये पुत्रे पुत्रत्वमिति धर्मं प्रति कारणं स्वात्मनि स्वस्मिन् स्वस्यां कर्तृत्व कथं भवति? अनुभवः एव अनुभवस्य कर्ता भवति वा? अनुभवः ज्ञानमेव ज्ञातृ भवति वा? न भवति। अतः ज्ञाने ज्ञातृत्वाध्यासः। ज्ञानभिन्नं वस्तु नास्ति, ज्ञानभिन्नपदार्थः नास्ति। अतः मनुष्योऽहम् इति तदेव शङ्कितम् अत्र ज्ञानभिन्नपदार्थः नास्ति इत्येव शङ्कितः। तस्य निराकरणं कृत्वा नास्ति इति कृत्वा एव अस्य अध्यासः भवति इति कथं वक्तुं शक्यते?
तथा अस्ति किं पृष्टम् अहं जानामि इति ज्ञातृता प्रतीति सिद्धा इति अहं जानामि इति इत्यनेन ज्ञातृत्वम् उल्लिख्यते इदं ज्ञातृत्वं प्रतीति सिद्धं भवति चेत् ज्ञातानां कश्चित् पदार्थः नास्ति इति कथं वक्तुं शक्यते अहमर्थः ज्ञातृत्वेन ज्ञायते किल तर्हि ज्ञातानां कश्चित् पदार्थः नास्ति इति कथं वक्तुं शक्यते इति पृष्टं प्रश्नस्तु सुलभः किल समाधानं किम् उच्यते सा भ्रान्तिसिद्धा इयं ज्ञातृता भ्रान्तिसिद्धा इति अनेन प्रतिज्ञा क्रियते शुक्तिशकले रजतत्वं यथा भ्रान्तिसिद्धं तद्वत् ज्ञातृत्वमपि भ्रान्तिसिद्धम् इत्युच्यते ज्ञातृत्वं भ्रान्तिसिद्धं ज्ञातृत्वस्वरूपत्वात् इत्युच्यते इदं ज्ञातृत्वं भ्रान्तिसिद्धं अत्र सप्तटिकायाम् एवम् उक्तमस्ति देहादि ज्ञातृत्वं भ्रान्तिसिद्धं ज्ञातृत्वस्वरूपत्वात् इति अनुमानम् अत्र विवक्षितम् ज्ञातृत्वस्वरूपत्वात् इत्युक्तौ कथं तत्र हेतुहेतुमद्भावः ज्ञातृत्वस्वरूपत्वं कुत्र अस्ति देहात्मभ्रमः वर्तते देहे ज्ञातृत्वस्वरूपत्वं देह ज्ञातृत्वे अस्ति अनुभूतेः स्वात्मनि कर्तृत्वयोगात् इत्युक्तम् तत्र देहादिषु ज्ञातृत्वं यथा वा भ्रान्तिसिद्धं देहादिषु ज्ञातृत्वं यथा वा भ्रान्तिसिद्धं तथापि आत्मन्यपि ज्ञातृत्वं भ्रान्तिसिद्धम् इत्युच्यते पूर्वं किमुक्तम् अनुभूतिरेव आत्मा इत्युक्तम् आत्मनि ज्ञातृत्वम् अवगम्यते इति भवता उच्यते चेत् तत्र उच्यते देहादिषु ज्ञातृत्वं परमते भ्रान्तिसिद्धं किल नैयायिकः देहः ज्ञाता इति वदति वा देहादिषु ज्ञातृत्वं यथा भ्रान्तिसिद्धं तथा आत्मन्यपि ज्ञातृत्वं भ्रान्तिसिद्धम् आत्मा च अनुभूत्यपेक्षया भिन्नो नास्ति तदेव वदति अनुभूते स्वात्मनि कर्तृत्वयोगात् इति ग्रन्थेन अत्र स्वात्मनि इत्यस्य स्वापेक्षया अभिन्ने आत्मनि इत्यर्थः अथवा स्वस्याम् इत्यर्थः अर्थद्वयोपि सम्भावितम् अतः मनुष्योऽहम् इत्यत्यन्तबहिर्भूत मनुष्यत्वादिविशिष्टपिण्डात्माभिमानवत् ज्ञातृत्वमपि अध्यस्तं पश्यतु तत्त्वटीकायां देहादिषु ज्ञातृत्वं यथा मिथ्याभूतं तद्वत् अत्रापि ज्ञातृत्वं मिथ्याभूतम् इति लिखितम् इदं भाष्यपङ्क्ता एव अस्ति भाष्यकारेणैव उच्यते मनुष्योऽहमिति अत्यन्तबहिर्भूतमनुष्यत्वादिविशिष्टपिण्डे आत्माभिमानः यथा भवति तद्वत् ज्ञातृत्वमपि अध्यस्तम् ज्ञातृत्वमपि तत्र अनुभूतौ अध्यस्तं वर्तते किं नाम ज्ञातृत्वं ज्ञानक्रिया कर्तृत्वं ज्ञानं तु क्रिया भवति वा इति न प्रष्टव्यं ज्ञाधात्वस्थः किल अतः ज्ञानक्रिया इत्युक्तं ज्ञानक्रिया कर्तृत्वं कर्तृत्वमस्ति वा तदनुकूलकृतिमत्वम् अस्ति वा इति न प्रष्टव्यं तदाश्रयत्वेन कर्तृत्वम् इत्युच्यते
परन्तु ज्ञानक्रियाकर्तृत्वम् इति प्रयोगः युक्तः एव भवति